तत्र सरो रसः इत्यादौ विपरीत अर्थबोध आपत्तिः इत्युक्तं। सरः इत्युच्यते केनचित्, तत्र सकारः प्रथमम् उच्चारितः, तत्र सकारस्य प्रत्यक्षत्वं जायते, तदनन्तरं सकारः नष्टः, तस्य स्मरणं तु संस्कारः तु जातं, तदनन्तरं रेफः उच्चारितः, रेफस्य अनुभवः तत्र वर्तते। एवम् अनुभवस्थले प्रथमं सकारः, सकारोत्तर अकारोत्तर रेफोत्तर आकारः सर इति। एवं येन क्रमेण अनुभवः जातः तेनैव क्रमेण तस्य संस्कारः इत्यत्र प्रमाणं नास्ति, अनुगमकं नास्ति। अतः कदाचित् वैपरीत्येनापि प्रत्येकम् अन्यार्थप्रतीतिः स्यात्। रस इति उच्चारिते सरसः प्रतीतिः स्यात्, सर इत्युच्चारिते रसस्य प्रतीतिः स्यात्, एवं नदी इत्युच्चारिते दीनस्य प्रतीतिः स्यात् इत्यादि प्रथम इत्यादि तृतीयपक्षे दोषः प्रतिपादितः। किञ्च सर्वेषु अपि पक्षेषु अयं दोषः भवति। उत्पत्तिविनाशवद वर्ण समुदायरूपपदस्य मनुष्यादिवद भेदे एक इन्द्रशब्दः क्रतुशते प्रादुर्भूतो युगवद सर्वयागेषु अङ्गं भवति इति। भाष्यविरोधापत्तिश्च प्रादुर्भूतो अभिव्यक्तः। किञ्च अयं दोषः सर्वेषु अपि पक्षेषु, सर्वेषु अपि नैयायिकोक्तेषु मतेषु भवति। वर्णाः अनित्याः, उत्पत्तिविनाशसहिताः भवन्ति वर्णाः। तथा च वर्णाः यदि उत्पत्तिविनाशसहिताः सन्ति तर्हि मनुष्यादिवत् स्यात् वर्णानामपि स्थितिः। मनुष्यादयः, मनुष्यः अस्तु, सिंहो वा अस्तु, कश्चन मृगः अस्तु, तेषां सर्वेषामपि उत्पत्तिः वर्तते, विनाशोऽपि वर्तते। तद्वत् उत्पत्तिविनाशवदां वस्तूनां बहुत्वम्। एकः मनुष्यः उत्पत्तिवान् भवति, तस्य नाशोऽपि भवति, सः मनुष्यः अन्यस्मात् भिन्नः भवति। एकः मनुष्यः उत्पत्तिविनाशवान्, सः अन्यस्मात् मनुष्यात् भिन्नः भवति। एकः मृगः इतरस्मात् भिन्नः भवति। एकः खडः अपरस्मात् खडात् भिन्नः भवति। खडोऽपि उत्पत्तिविनाशसहितः। खडः पदार्थः एकः इतरस्मात् भिन्नः भवति। तद्वत् वर्णोऽपि एकः खडशब्दः अन्यस्मात् भिन्नः भवति। यथा एकः खडः अन्यस्मात् खडात् भिन्नः भवति, तद्वत् एकः खडशब्दः इतरस्मात् भिन्नः भवति इत्यादि दोषः। अस्तु भेदः, को दोषः? एकः खडः अपरस्मात् खडात् भिन्नः अस्तु, भाष्यविरोधः स्यात्। कः भाष्यविरोधः? एक इन्द्रशब्दः क्रतुशते प्रादुर्भूतः प्रत्येकं सर्वत्र अङ्गं भवति इति भाष्यकारेण उक्तम्। एकः इन्द्रशब्दः क्रतुशते प्रादुर्भूतः, क्रतुशते शतसङ्ख्याके कृतौ प्रादुर्भावः सर्वत्र अङ्गं भवति, सर्वयागेषु अङ्गं भवति। तत्र एक इन्द्रशब्दः, तस्य प्राधान्यम्। इन्द्रशब्दः एक एव, एकः इन्द्रशब्दः एक एव भवति इत्युक्तं। तथा च घटशब्दोऽपि एक एव, तत्र न भेदः। शब्दानां नित्यत्ववत् एकत्वमपि अस्माभिः अङ्गीक्रियते। शब्दानाम् भिन्नत्व, शब्दानां नित्यत्ववत् एकत्वमपि अङ्गीक्रियते। अतः एकः खडशब्दः, अपरः खडशब्दः, तृतीयः खडशब्दः सर्वेपि एक एव।
तस्य एकत्वस्य नाशः स्यात्। कथमुच्यते तर्हि? उत्पत्तिविनाशवत् वर्णाः उत्पत्तिविनाशवन्तः इति उच्यते। तर्हि इदानीमपि वृत्त्याश्रयः शब्दः कः इति न उक्तं भवति। वृत्त्याश्रयः शब्दः कः इति प्रश्ने वर्णाः प्रत्येकं न वृत्त्याश्रयः उत्तरवर्णानाम् उच्चारणवैयर्थ्यापत्तेः। उच्चरितप्रध्वंसिनां वर्णानां समुदायः न स्यादित्यतः समुदायस्यापि वाचकत्वं नास्ति, वृत्त्याश्रयत्वं नास्ति। तदनन्तरं तद् बाधनाय नैयायिकैः त्रीणि कार्याणि उक्तानि, तेषाम् असाधुत्वमपि प्रतिपादितम्। अत्र लघुमञ्जूषायां पक्षद्वयमेव उक्तं, तृतीयपक्षः न उक्तः। तृतीयपक्षः कः? यद्वा पूर्वपूर्ववर्णानुभवजन्य संस्कारसध्रीचीन इति तृतीयपक्षः उक्तः। सः तृतीयपक्षः लघुमञ्जूषायां नास्ति। प्रथमपक्षः द्वितीयपक्षः च वर्तते। तृतीयपक्ष अभावात् सरोरसः इत्यादौ दोषः नास्ति। तदप्यत्र तत्र निरूपितं वर्तते। सरोरसः इत्यादौ आनुपूर्वीलाभात् इति। अतः इदमपि वक्तव्यं, प्रथमपक्षे सरोरसः इत्यादौ दोषः नास्ति। कुतः दोषः नास्ति? सरः इत्युच्चारितः सकारः उच्चारितः, तस्य संस्कारः आकारे अनुवर्तते, तस्य संस्कारः रेफे अनुवर्तते। तथा च अन्तिमे अकारे उच्चारिते सकार अकार रेफादीनां संस्कारः तत्र वर्तते। ततः वैपरीत्यं न स्यात्। तृतीयपक्षे एव सरोरसः नदीदीनः इत्यादीनां विपरीतबोधः स्यात्। प्रथमपक्षे तादृशदोषः नास्ति। तदपि तत्र लघुमञ्जूषायां प्रदर्शितं वर्तते। एवं सर्वमुक्तं, तथापि किं न उक्तं भवति? वृत्त्याश्रयः कः, वृत्त्याश्रयः शब्दः कः इति चोद्यस्य समाधानम् इदानीं न उक्तं भवति। ननु कस्तर्हि वृत्त्याश्रयः शब्दः? पुनः अतः पुनः चोद्यमावर्तते। कः पुनः वृत्त्याश्रयः शब्दः? पुनः एवं वस्तुषु उक्तेषु वृत्त्याश्रयः शब्दः कः इति भवता न उक्तम्, अतः उच्यताम् इति चेत् सस्फोटात्मक इति गृहाणां। वृत्त्याश्रयः शब्दः स्फोटात्मकः, स्फोटरूपः इति गृहाणाम् इति बुध्यताम् इति तत्र। एवं पुनरपि चोद्यं, कः स्फोटः? ननु कः स्फोटः? वृत्त्याश्रयः शब्दः कः? वृत्त्याश्रयः शब्दः स्फोटः। कः स्फोटः? किं स्फोटशब्देन कस्य ग्रहणं? स्फोटरूपः इति गृहाण इत्युक्तं। कस्य ग्रहणं? स्फोटशब्दस्य को अर्थः? स्फोटः कः इति पुनरपि संशयः। तत्र स्फोटस्वरूपम् उच्यते। चतुर्विधा हि वागस्ति, परा पश्यन्ति मध्यमा वैखरी इति। चतुर्विधा वाक् चतुर्विधा, परा पश्यन्ति मध्यमा वैखरी इति। इदमेव तत्र भाष्ये ऋग्वेदमन्त्रेण सूचितं। चत्वारि वाक्परिमिता पदानि यानि विदुर्ब्राह्मणा ये मनीषिणः त्रीणि गुहायां निहिता नेङ्गयन्ति तुरीयं वाचो मनुष्या वदन्ति इति। चत्वारि वाक्परिमिता पदानि, चत्वारि पदानि वाक्परिमितानि विद्यन्ते, वाचापरिमितानि चत्वारि पदानि विद्यन्ते। त्रीणि गुहायां निहितानि, गुहायाम् अज्ञानरूपायां गुहायाम् अन्तस्थ शरीर अन्तर्भागे वर्तमानासु गुहासु निक्षिप्ताः। न अङ्गयन्ति, न चेष्टन्ते, तेषां चेष्टा नास्ति, स्पन्दनमेव नास्ति। तुरीयं वाचः मनुष्या वदन्ति। वाचः तुरीयं भागः, चतुर्थः भागः मनुष्याः वदन्ति इति तत्र यदुक्तं
തദേവ പര പശ്യന്തി മധ്യമ വൈഖരി ഇതി ചതുർഭാഗേണ ഉച്യത്തെ. തത്ര മൂലാധാരസ്ഥ പവനസംസ്കാരീഭൂത മൂലാധാരസ്ഥ ശബ്ദഃ ബ്രഹ്മരൂപ സ്പന്ദശൂന്യ ബിന്ദുരൂപിണി പരാവാഗ് ഉച്യത്തെ. തത്ര മൂലാധാരസ്ഥിത പരാവാഗ് ഉച്യത്തെ. അഥവാ മൂലാധാരസ്ഥിത വാക്ക് പരാ ഇത്യുച്യത്തെ. മൂലാധാരസ്ഥിത വാക്ക് പര ഇത്യുച്യത്തെ. മൂലാധാരസ്ഥിത തത്ര മൂലാധാരസ്ഥ വായുസംസ്കാര ഉദ്ഭൂത. തത്ര കസ്യാപി അസ്യ ജ്ഞാനം ആവശ്യകം. തത്ര ഉച്യത്തെ ശബ്ദഃ കഥം ജായത്തെ അധഃ അഥവാ അഭിവ്യജ്യത്തെ ഇതി ചേത് ആത്മാ ബുദ്ധ്യാ സമേത്യർത്ഥാൻ മനോയുക്തേ വിവക്ഷയ മനഃകായാഗ്നിമാഹന്തി സ പ്രേരയതി മാരുതം ഇതി ഇത്യുച്യത്തെ. ശിക്ഷായാം ഉച്യത്തെ. തത്ര വസ്തും അന്യം ബോധയിതും ഇച്ഛാ ജായത്തെ. ഘടപദാർത്ഥം ഇതരം പ്രതി ബോധയിതും ഇച്ഛാ ജായത്തെ. തദാനീം മനഃ വിവക്ഷയാ യുജ്യത്തെ. വക്തുമിച്ഛ വിവക്ഷ വിവക്ഷയാ യുജ്യത്തെ. വിവക്ഷയാ യുജ്യത്തെ തത്സമയെ മനഃ കായാഗ്നിമാഹന്തി. അഗ്നിः ശരീരാന്തർഭാഗേ വർത്തते. തം കായാഗ്നിം മനഃ ആഹന്തി. സഹ കായാഗ്നിः മാരുതം പ്രേരയതി. മാരുതസ്യ വായോः സഹായാദേവ തത്ര തത്ര ശരീര അന്തർഭാഗേ വായോः അഭിഘാതാദേവ ശബ്ദാനാം ഉൽപ്പത്തിः അഥവാ ശബ്ദാനാം അഭിവ്യക്തിः. ഇദാനീം ശരീര അന്തർഭാഗേ മൂലാധാരേ വായുः വർത്തते. മൂലാധാരः കുത്ര ഇതി ചേത് ശരീരസ്യ മധ്യഭാഗേ മൂലാധാരः ഇത്യുച്യത്തെ. ശരീരസ്യ മധ്യഭാഗേ പായോः ദ്വ്യങ്കുലം ഉപരി ലിംഗാത് ദ്വ്യങ്കുലം അധഃ ഏകാങ്കുല പരിമാണः ശരീരസ്യ മധ്യഭാഗः. സः കേന ഉച്യത്തെ മൂലാധാരः ഇതി ഉച്യത്തെ. മൂലാധാരः മൂലചക്രം ഇത്യപി ഉച്യത്തെ. കുണ്ഡലിനി ഇതി ച ഉച്യത്തെ മധ്യഭാഗः. തത്ര വായുः വർത്തते. തത്ര വർത്തമാനः വായുः തത്ര മൂലാധാരസ്ഥ പവനः തേന പവനേന സംസ്കാരീഭൂത. തേന പവനേന സംസ്കൃതാ വാക്ക്. വാക്കിദാനീം കുത്ര വർത്തते? തേന പവനേന മൂലാധാരേ പവനः വർത്തते. വായുः വർത്തते. തേന അഭിവ്യക്ത വാക്ക് ഇത്യുച്യത്തെ. വാക്ക് കുത്ര വർത്തते? വാക്ക് സ്ഫോടരൂപः വാക്ക് സർവത്രാപി വർത്തते. അന്യഥാ അഭിവ്യക്തിः न स्यात्. അഭിവ്യക്തിരേവ അസ്മാഭിരുച്യത്തെ न तु उत्पत्तिः उच्यते. यदि वाचः अभिव्यक्तिरेव उच्यते तर्हि किं वक्तव्यं? वाक् तत्र तत्र वर्तते. मूलाधारे वर्तते, नाभ्यां वर्तते, उरसि वर्तते, कण्ठे वर्तते, सर्वत्रापि वर्तते. अतः मूलाधारस्थितेन वायुना संस्कृता वाक् तत्रस्थ वाक् संस्कारीभूत. मूलाधारस्थ शब्दः मूलाधारस्थः वाक् शब्दब्रह्मरूपः. सा वाक् मूलाधारस्थिता वाक् शब्दब्रह्म इति प्रतिपाद्यते. शब्दब्रह्म इति उच्यते. स्पन्दशून्य ब्रह्मरूप स्पन्दशून्य. स्पन्दः क्रियाशून्य. स्पन्दः नास्ति तत्र, अतः श्रोतुं न शक्यते इत्यादिकं. स्पन्दशून्य बिन्दुरूपिणी. बिन्दु इत्येतत् चिच्छक्तिः. जगत्सृष्टिकाले वर्तमानः ज्ञानशक्ति चिच्छक्ति.
चिच्छक्तिरेव बिन्दुः इत्युच्यते। बिन्दुरूपा भवति तत्रस्थ वाक्। तथा च मूलाधारे वायुः वर्तते, तत्र अदृश्यरूपेण अथवा श्रोतुम् अशक्यत्वेन रूपेण स्फोटरूपेण तत्र शब्दोऽपि वर्तते। तत्रस्थः वायुः अमुं शब्दं संस्करोति। तेन संस्कारेण तत्र वाक् जायते। वाक् न जायते, वाक् अभिव्यज्यते। सा वागेव ब्रह्मरूपा इत्युच्यते, शब्दब्रह्म इत्युच्यते। तस्य क्रिया नास्ति, सा निस्पन्दा भवति, बिन्दुरूपा च भवति। बिन्दुरूपिणी परा वाक् उच्यते। सा एव वाक् परा इत्युच्यते। तद् अत्रैव उच्यते परा वाक् मूलचक्रस्था इति। मूलचक्रस्थ मूलाधारस्थ वाक् परा इति उच्यते। तादृशवाक् अस्ति इति कस्यापि केवलं शास्त्रकाराणामेव तादृशः काचन वाक् तत्र अस्ति इति बोधः। इतरेषां वाचः बोधः एव नास्ति। अतः गुहायां निक्षिप्तम् इत्येवं ऋग्वेदेन उक्तम्। तदनन्तरं वागुच्यते नाभिपर्यन्तमागच्छता तेन वायुना अभिव्यक्ता मनोगोचरीभूता पश्यन्ति वाक् उच्यते। नाभिपर्यन्तम् आगच्छता तेन वायुना, मूलाधारस्थितः वायुः ऊर्ध्वं गच्छति। ऊर्ध्वं गमनकाले नाभिपर्यन्तम् आगच्छति। नाभिपर्यन्तं तत्रापि स्फोटः वर्तते। नाभिपर्यन्तम् आगच्छता वायुना तत्रत्यस्फोटः अभिव्यक्तः भवति, अथवा तत्रत्यं वाचं द्योतयति। सा वाक् पश्यन्ति इत्युच्यते। पश्यन्ति तु मनोगोचरा न इन्द्रियगोचरा इत्यर्थः। परा वाक् मनसोऽपि न गोचरा, पश्यन्ति वाक् मनोगोचरा भवति, न तु इन्द्रियगोचरा भवति। नाभिपर्यन्तमागच्छता तेन वायुना अभिव्यक्ता वाक् मनोगोचरीभूता पश्यन्ति इत्युच्यते। पश्यन्ति वाक् इत्युच्यते। एतद्द्वयं वाग्ब्रह्म योगिनां समाधौ निर्विकल्पक सविकल्पक ज्ञानविषय इत्युच्यते। एतद् द्वयं परा वाक् पश्यन्ति वाक् च। एतद्द्वयं वाग्ब्रह्म शब्दब्रह्म एवञ्च परा वाक् शब्दब्रह्म भवति। पश्यन्ति वाक् अपि शब्दब्रह्म शब्देन प्रतिपाद्यते, शब्दब्रह्मैव भवति। योगिनां समाधौ ज्ञानविषयः भवति। योगिनां समाधौ, समाधिः नाम किम् इति चेत् समाधेः लक्षणं तत्र उक्तं भवति। तत्र सूतसंहितादौ समाधेः लक्षणमुक्तं। सोऽहं ब्रह्म न संसारी, अहं ब्रह्मैव भवामि, न संसारी भवति, न संसारे पतितः भवति। पुनः मत्तोऽन्यो न अन्यत्, मत्तः अन्यत् किमपि न भवति। अहमेव वर्तते, भवानपि अहमेव, सोऽपि अहमेव, अहमेव ब्रह्म, अहमेव ब्रह्म, न अन्यत् कोऽपि वर्तते इत्येवम् इति या विद्यात् इत्येव ज्ञानं यस्य वर्तते तादृशी अवस्था किमुच्यते? तादृशी अवस्था समाधिः उच्यते। पुनरपि समाधिस्तु समाधानं जीवात्मपरमात्मयोः इत्युच्यते। समाधिस्तु समाधानं जीवात्मपरमात्मयोः, जीवात्मपरमात्मनोः समाधानं युगपद स्थितिः तदेव समाधिः उच्यते।
പുനരപി ബ്രഹ്മണ്യേവ സ്ഥിതിർയാസ സമാധി പ്രത്യഗാത്മനഃ. പ്രത്യഗാത്മനഃ ബ്രഹ്മണി ഏവ സ്ഥിതിഃ യാ സാ സമാധിഃ ഉച്യത്തെ. സർവേഷാം ഏക ഏവ അർത്ഥഃ. ബ്രഹ്മണഃ ജീവാത്മനാ സഹ യൗഗപദ്യം ഐക്യം താദൃശി അവസ്ഥ ഏവ സമാധിഃ ഉച്യത്തെ. താദൃശ അവസ്ഥായാം സമാധി അവസ്ഥായാം യോഗിനഃ ജ്ഞാനവിഷയോ ഭവതി. യോഗിനഃ കീദൃശः ജ്ഞാനവിഷയः? നിർവികൽപക സവികൽപക ജ്ഞാനവിഷയः ഭവതി. നിർവികൽപः സവികൽപകः इत्युच्यते. तत्र विशेषणविशेष्यभावेन पदार्थानां ज्ञानं सविकल्पकं. विशेषविशेषकभाव अभावेन यत्किञ्चित् इत्यादि खडादिरूपेण केवल खडः पडः इत्यादिरूपेण ज्ञानं निर्विकल्पकं भवति. तत्र खडत्वविशिष्टः खडपदार्थः इत्यादि विशेषणविशेष्यभावेन यदा ज्ञानं भवति तदा सविकल्पकः इत्युच्यते. तादृशज्ञान अभावे निर्विकल्पः इत्यपि उच्यते. तत्र निर्विकल्पकज्ञाने सविकल्पकज्ञाने च अस्य स्फोटस्य ग्रहणं भवति. कस्य स्फोटस्य? पश्यन्ति इति नामकस्य स्फोटस्य ग्रहणं भवति. नाभिप्रदेशे अभिव्यक्तस्य स्फोटस्य ग्रहणं भवति. ततो हृदयपर्यन्तमागच्छता तेन वायुना अभिव्यक्ता तत्तदर्थवाचक स्फोटशब्दरूप श्रोत्रग्रहण अयोग्यत्वेन सूक्ष्म जपादौ बुद्धिनिर्ग्राह्यः मध्यमा वागुच्यते. ततः नाभिदेशात् हृदयपर्यन्तम् आगच्छता तेन वायुना. वायुः हृदयपर्यन्तम् आगच्छति. तेन तत्रापि स्फोटस्य संस्कारः भवति. तेन संस्कारेण तत्रत्यः स्फोटः अभिव्यक्तः भवति. नाभिदेशात् वायुः ऊर्ध्वं गच्छति. ऊर्ध्वं गत्वा हृदयाकाशे भवति, हृदये भवति. हृदयस्थितः वायुः तत्रत्यं स्फोटम् अभिव्यनक्ति. तेन च तत्र स्फोटस्य अभिव्यक्तिः भवति. सः स्फोटात्मकः शब्दः मध्यमा इत्युच्यते. तादृशः हृदयदेशस्थितः स्फोटः मध्यमा वाक् इत्युच्यते. मध्यमा वाक् तदर्थवाचकस्फोटशब्दरूप. तत्तदर्थवाचकस्फोटरूप खडशब्दः तादृशं पदार्थं खडरूपं पदार्थं बोधयति. गौः इत्येतत् तादृशं पदार्थं शासनालाङ्गूलादिवत् पदार्थं बोधयति इत्यादिरीत्या तत्तदर्थबोधकस्फोटरूपं वाचं व्यञ्जयति इति. स्फोटशब्दरूप तस्य श्रोत्रग्रहण अयोग्यत्वात् इतरेषां श्रोत्रग्राहकत्वं तत्र नास्ति. श्रोत्रेण गृहीतुम् अशक्यः भवति सः. अतः सूक्ष्मतर. सः सूक्ष्मः शब्दः. हृदयस्थितः शब्दः स्फोटः सूक्ष्मः भवति. सूक्ष्मः तथापि यद्यपि सूक्ष्मः तथापि बुद्धिनिर्ग्राह्यः. प्रयोक्तुः बुद्धिनिर्ग्राह्यः. तद्वत् बुद्धिनिर्ग्राह्यः जपादौ उपांशोच्चारणे बुद्धिनिर्ग्राह्यः भवति. जपादौ आत्मनः उच्चारयितुः बुद्धिनिर्ग्राह्यः भवति. परन्तु अन्यस्य श्रोत्रेण गृहीतुं न शक्यते. तथा च मध्यमानादः मध्यमा इति उक्तः वाक् तत्र श्रवणं वर्तते. कस्य श्रवणं? कर्णपिधानं क्रियते. कर्णपिधाने जपादौ बुद्ध्या तस्य बुद्ध्या प्रयोक्तुरेव श्रवणं भवति. इतरस्य अपरस्य श्रोत्रेण गृहीतुं न शक्यते. तादृशा वाक् मध्यमा इत्युच्यते.
മാധ്യമാ വാക്കുച്യത്തെ. തഥാ ആസ്യപര്യന്തമാഗച്ഛത തേന വായുന ഊർധ്വമാക്രാമത ച മൂർധാനമഭിഹത്യ പരാവൃത്യ ച തത്തതസ്ഥാനേഷു അഭിവ്യക്ത പരശ്രോത്രേണാഭിഗ്രാഹ്യ വൈഖരീവാഗ് ഉച്യത്തെ. തതഃ ഹൃദയദേശാത് ആസ്യപര്യന്തം ആഗച്ഛത. ഉപരി ഗച്ഛൻ ആസ്യപര്യന്തം മുഖപര്യന്തം ആഗച്ഛത തേന വായുന ഊർധ്വമാക്രാമത. ഊർധ്വമാക്രമ്യ മൂർധപര്യന്തം ഗച്ഛതി. നതു കേവലം ആസ്യപര്യന്തം ആഗച്ഛതി, ആസ്യപര്യന്തം ആഗച്ഛതി. തതഃ ഊർധ്വം മൂർധപര്യന്തമപി ഗച്ഛതി. തതഃ പ്രതിനിവൃത്തത്തെ. മൂർധപര്യന്തം ഗത്വാ തസ്മാത് പ്രതിനിവർത്തത്തെ. പ്രതിനിവൃത്യ ച ആസ്യേ മുഖേ തത്തതസ്ഥാനേഷു വായോः അഭിഘാതാത് ജായമാനഃ വൈഖരി ശബ്ദഃ വൈഖരി ധ്വനിഃ വൈഖരി ധ്വനിഃ ഇതി ഉച്യത്തെ. സ ഏവ പരസ്യ ശ്രോത്രേണ ഗൃഹീതം യോഗ്യ ഇതി. ഏവം ച തതഃ ആസ്യപര്യന്തമാഗച്ഛത തേന വായുന തേന വായുന യഹ വായുഃ ഹൃദയേ ആസീത് തേന വായുന ഊർധ്വമാക്രാന്തഃ ഊർധ്വം അതിക്രാമത ആസ്യാദപി ഊർധ്വം ആക്രാമത മൂർധാനം അഭിഹത്യ മൂർധപര്യന്തം ഗച്ഛതി. തത്ര അഭിഗത്വ പുനഃ പ്രതിനിവൃത്തമാനഃ പരാവൃത്യ പ്രതിനിവൃത്തമാനഃ തത്തത് സ്ഥാനേഷു കണ്ഠ താലു ഓഷ്ഠാദി സ്ഥാനേഷു അഭിഘാതാത് അഭിവ്യക്തഃ പരശ്രവണ ഗോചരഃ അഥവാ ശ്രവണേനാപി ഗൃഹീതം ശക്യഃ വൈഖരീവാഗ് ഉച്യത്തെ. ഏതദേവ അത്ര ഉക്തം ഭവതി. പരാവാങ് മൂലചക്രസ്ഥ പശ്യന്തി നാഭിസംസ്ഥിത ഹൃദിസ്ഥ മധ്യമാജ്ഞേയ വൈഖരി കണ്ഠദേശക ഇതി. മൂലചക്രസ്ഥ വാക്ക് പരാജ്ഞേയ, നാഭിസംസ്ഥിത വാക്ക് പശ്യന്തി ജ്ഞേയ, ഹൃദിസ്ഥ വാക്ക് മധ്യമ ജ്ഞേയ, കണ്ഠദേശക വാക്ക് വൈഖരി ജ്ഞേയ ഇത്യന്വയഃ. വൈഖര്യാദി കൃതോ നാദഃ പരശ്രവണഗോചരഃ മധ്യമയാ കൃതോ നാദഃ സ്ഫോടവ്യഞ്ജക ഉച്യത്തെ. വൈഖര്യാഹി കൃതോ നാദഃ പരശ്രവണഗോചരഃ. വൈഖര്യാ കൃതഃ നാദഃ ശബ്ദ ഏവ ആകാരാദി ശബ്ദ ഏവ പരശ്രവണഗോചരഃ ഭവതി. പരസ്യ ശ്രോത്രേണ ഗൃഹീതം യോഗ്യഃ ഭവതി. മധ്യമയാ കൃതോ നാദഃ സ്ഫോടവ്യഞ്ജകഃ ഉച്യത്തെ. മധ്യമയാ കൃതഃ നാദഃ, നാദഃ മധ്യമയാമപി ജായത്തെ, ഹൃദയദേശേപി ജായത്തെ, നാദഃ ജായത്തെ, നാദഃ അഭിവിജ്യത്തെ, അത ഏവ ഉച്യത്തെ. കർണപിധാനാദൗ ജപാദൗ ആത്മനാ ശ്രോതും ശക്യത്തെ ഇത്യുക്തം. നാദഃ തത്ര ജായത്തെ പരന്തു പരശ്രവണഗോചരഃ ന ഭവതി. വൈഖര്യജാതഃ നാദഃ ഏവ പരശ്രവണഗോചരഃ ഭവതി. മധ്യമയാ ജാതഃ നാദഃ തു സ്ഫോടവ്യഞ്ജകഃ ഭവതി. നാദഃ ധ്വനിഃ സ്ഫോടവ്യഞ്ജകഃ ഭവതി. കഥം ഉച്ചാര്യത്തെ, കഥം ശ്രവണം ഭവതി, തത്ര കഥം സ്ഫോടധ്വനിരൂപേണ വിഭാഗः ക്രിയते इत्येतत् पश्चात् अत्रैव वक्ष्यते. इदानीं किमुक्तं भवति? शरीर अन्तर्भागे चतुर्षु भागेषु शब्दः वर्तते. मूलाधारस्थितः शब्दः मूलाधारस्थेन वायुना संस्कृता भवति. सा वाक् परा इत्युच्यते. निस्पन्दा भवति, स्पन्दहीना भवति, क्रियाहीना भवति. केनापि आत्मनापि स्वयमपि श्रोतुं न शक्यते. सः
शब्दब्रह्म भवति। तदनन्तरं मूलाधारात् ऊर्ध्वं गतः वायुः नाभिदेशे तिष्ठति। नाभिदेशेऽपि शब्दः वर्तते। तत्र नाभिदेशस्थं शब्दं नाभिदेशस्थेन वायुना संस्कृतः भवति। सा च पश्यन्ति इत्युच्यते। पश्यन्ति केवलं मनोगोचरः भवति, वक्तुः मनोगोचरः भवति। न इतरैः श्रोतुं शक्यते, आत्मना अपि श्रोतुं न शक्यते, इन्द्रियेण गृहीतुं न शक्यते, श्रोत्रेन्द्रियेण गृहीतुं न शक्यते, अपि तु मनोगोचरः भवति, शब्दब्रह्मेव भवति। पश्यन्ति वागपि शब्दब्रह्मेव भवति। तदनन्तरं नाभिदेशात् उरसि हृदये हृदयं प्राप्तः भवति वायुः। तत्रापि शब्दः वर्तते। तत्र वायुना संस्कृतः सः शब्दः, सा वाक् मध्यमा इत्युच्यते। मध्यमा वाक् अपि शब्दब्रह्मेव भवति। तथा च परा, पश्यन्ति, मध्यमा इति त्रयमपि शब्दब्रह्मेव भवति। तथा तृतीया वाक् मध्यमा वाक्, स एव स्फोटः। स्फोटः मध्यमा वाक् एव केन उच्यते? स्फोटशब्देन उच्यते। तथा च वृत्त्याश्रयः शब्दः कः इति चोद्यं। वृत्त्याश्रयः शब्दः कः इत्युक्तौ स्फोटः इत्युक्तौ। को नाम स्फोटः इति संशये उत्तरं दत्तं। मध्यमा वाक् एव केन शब्देन उच्यते? स्फोटशब्देन उच्यते इति। हृदि स्थितः मध्यमा वाक् एव स्फोटशब्देन उच्यते। तस्मात् स्फोटादेव अर्थबोधः इति। एवञ्च वैखरी नाम का इति चेत् तत्र स्फोटः तत्र जातः, हृदये देशे स्फोटः जातः। ततः ऊर्ध्वं गच्छति वायुः, आस्यपर्यन्तम् आगच्छति, आस्यात् पुनरपि ऊर्ध्वं गत्वा मूर्धपर्यन्तं गच्छति। ततः प्रतिनिवर्त्य आस्ये मुखे कण्ठताल्वादिषु तत्तदस्थानेषु अभिव्यक्तः भवति। तेन च स्फोटः अभिव्यक्तः भवति। सः वैखरीनादः इत्युच्यते। तेन वैखरीनादेन स्फोटः अभिव्यक्तः भवति। हृदये स्थितः स्फोटः कस्यापि गृहीतुं न शक्यते, अपरेण श्रोत्रेन्द्रियेण गृहीतुं न शक्यते। तस्य श्रोत्रेन्द्रियेण ग्रहणार्थं भवति चतुर्थः वैखरीनादः। परश्रवणार्थमेव, परस्य श्रोत्रेण ग्रहणमेव कस्य प्रयोजनं? वैखरीनादस्य प्रयोजनम् इति चतुर्विधा वागुच्यते इत्युक्तं भवति। तत्र च हृदयदेशस्थिता वाक् स्फोटः इत्युच्यते। सः स्फोट एव कस्य व्यञ्जकः भवति? शब्दस्य वाचकः भवति, वृत्तेः आश्रयः भवति इत्युच्यते। एवं कः स्फोटः इत्युक्त्वा शब्दस्य व्यङ्ग्यव्यञ्जकभावः अत्र प्रतिपाद्यते। युगपदेव मध्यमवैखरीभ्यां नाद उत्पद्यते। तत्र मध्यमनादो अर्थवाचकस्फोटात्मकशब्दव्यञ्जकः, वैखरीनादो ध्वनिः सकलश्रोत्रमात्रग्राह्यो भैर्यादिनादवत् निरर्थकः। तत्र चतुर्षु स्थानेषु शब्दः अभिव्यज्यते इत्युक्तं। तत्र हृदयदेशे मध्यमायां वैखरी आस्ये वर्तते। वैखरी च नादः तत्र युगपदेव उत्पद्यते इति। मध्यमायां वाजि, वैखरी वाजि च
नादः युगपदेव उत्पद्यते. तत्रापि नादः वर्तते वैखर्यम्. अतः आत्मनः श्रवणगोचरम्, आत्मनः श्रोतुं शक्यते, जपादौ श्रोतुं शक्यते इत्युक्तं. तत्रापि नादः वर्तते. परन्तु यद्यपि तत्र उभयत्रापि नादः उत्पद्यते, तथापि तत्र मध्यमनादः अर्थवाचकस्फोटात्मकशब्दव्यञ्जकः. स्फोटात्मकशब्दव्यञ्जकः भवति मध्यमनादः. मध्यमनादः स्फोटव्यञ्जकः भवति. स्फोटः कीदृशः? अर्थरूपः, अर्थग्राहकः, अर्थबोधकः. अर्थरूपकः अर्थबोधकः भवति स्फोटः. स्फोटव्यञ्जकः भवति मध्यमनादः. मध्यमनादः स्फोटस्य व्यञ्जकः भवति. व्यञ्जकः इत्युक्तत्वात् तत्र व्यक्तिरेव न तु जननम् इत्यतः शब्दस्य नित्यत्वं वर्तते. तत्र स्फोटस्य व्यञ्जकः भवति अयं नादः, मध्यमायां वर्तमानः नादः. मध्यमा इति वाक् उच्यते. तत्र मध्यमायां वाचि वर्तमानः नादः स्फोटम् अभिव्यञ्जयति. स्फोटस्य अभिव्यञ्जकः भवति स्फोटम् अभिव्यक्ति, अथवा मध्यमनादात् अभिव्यक्तः भवति स्फोटः. स्फोटः कीदृशः? अर्थवाचकः. अर्थवाचकः खडादि पदार्थानां वाचकः. खडादिपदार्थानां वाचकः. खडादिपदार्थानां वाचकः इत्युक्तौ तादृशपदार्थ वृत्ति आश्रयः इत्यर्थः. वृत्त्याश्रयः स्फोटः. तस्य अभिव्यञ्जकः भवति मध्यमनादः. वैखरीनादस्तु ध्वनिः. वैखरीनादः ध्वनिः इत्युच्यते. ध्वनिः च सकलश्रोत्रमात्रग्राह्यः. सकलश्रोत्रमात्रं सकलेषां श्रोत्रमात्रग्राह्यः भवति ध्वनिः. सः ध्वनिः कस्मात् भवति? वैखरीनादात् भवति. सः भैर्यादिनादवत् निरर्थकः, अर्थशून्यः इति. एवञ्च किमत्र उक्तं भवति? तत्र मध्यमायां वैखर्यां च मध्यमा वैखरी इति वाचः संज्ञा. मध्यमायां वैखर्यां च नादः जायते. तत्र मध्यमनादः परश्रावणप्रत्यक्षः न भवति. तद् स्फोटं व्यञ्जयति. स्फोटः कः? अर्थबोधकः शब्दः स्फोट इत्युच्यते. अर्थबोधकः शब्दः तद् तत्र हृदये वर्तते. तं बोधयति अथवा तम् अभिव्यनक्ति मध्यमनादः. अतः स्फोटकः इत्यस्य उत्तरं भवति किं? मध्यमनादः स्फोटः इति उच्यते. स्फोट एव स्फोट एव अर्थं बोधयति. वैखरीनादस्तु भैर्यादिना ध्वनिः इत्युच्यते. सः ध्वनिः भैर्यादीनां ध्वनिवत् निरर्थक एव भवति. निरर्थकः तर्हि तस्य किं प्रयोजनम् इति चेत् परश्रवणगोचरः भवति. कर्णमात्रेण सर्वेषां कर्णैः श्रोतुं शक्यः भवति वैखरीनादः ध्वनिः इति. मध्यमनादश्च सूक्ष्मतरः कर्णविधाने जपादौ च सूक्ष्मतरवायुव्यङ्ग्यः शब्दब्रह्मरूप स्फोटव्यञ्जकश्च. एतत् सर्वम् उक्तमेव भवति. मध्यमनादश्च सूक्ष्मतरः भवति. सूक्ष्मतरः कर्णविधाने जपादौ च श्रोतुं शक्यते आत्मनः इत्युक्तं भवति. जपादौ च सूक्ष्मतरवायुव्यङ्ग्यः. सूक्ष्मतरवायुव्यङ्ग्यः. सूक्ष्मतरवायुव्यङ्ग्यः अतः शब्दोऽपि सूक्ष्मतरः भवति. शब्दब्रह्मरूप स्फोटव्यञ्जकश्च. तादृशमध्यमनादव्यङ्ग्यः शब्दः स्फोटात्मको ब्रह्मरूपो नित्यश्च.
तादृश मध्यमानादव्यङ्ग्यः स्फोटः स्फोटकः इत्यस्य उत्तरं तादृशः मध्यमानादव्यङ्ग्यः स्फोटः स्फोटः कीदृशः भवति ब्रह्मरूपः नित्यश्च भवति स्फोटः ब्रह्मरूपः भवति स्फोटो नित्यः अतः स्फोटमाश्रित्यैव वैयाकरणानां मते शब्दः नित्यः इत्युच्यते स्फोट एव नित्यः ध्वनिस्तु अनित्यः निरर्थकः च भवति अतः उच्चरितप्रध्वंसित्वं ध्वनीनाम् अस्त्येव स्फोटस्तु नित्यः एकः इत्यपि वक्तव्यं स्फोटः एकः नित्यः इति तदेव वाक्यपदीयकारेण उक्तम् इत्युच्यते तदाह हरिः अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति अनादिनिधनम् आद्यन्तरहितम् आद्यन्तविहीनं शब्दतत्त्वं यदक्षरं शब्दतत्त्वम् अक्षरम् अक्षरशब्दस्य न क्षरतीत्यक्षरम् इत्यर्थस्वीकारे नाशरहितम् इत्यर्थः न क्षरतीत्यक्षरम् इत्यर्थस्वीकारे नाशरहितम् इत्यर्थः परन्तु तादृशः अर्थः अनादिनिधनम् इत्यनेनैव सिद्ध्यति अनादिनिधनं ब्रह्म भवति इति अनादिनिधनम् इत्यनेन नित्यत्वम् उक्तं भवति अतः अक्षरमित्यस्य अश्नोति इत्यक्षरम् इति विग्रहः कर्तव्यः अश्नोति इति अक्षरम् अश्नोति व्याप्नोति सर्वत्र व्याप्नोति इति अक्षरं यत्र यत्र पदार्थः वर्तते तत्र तत्र शब्दोऽपि वर्तते अक्षरं वर्तते अक्षरं सर्वत्र व्याप्नोति अतः अश्नोति इत्यक्षरम् इत्यनेन सर्वव्यापकत्वं कस्य भवति शब्दस्य भवति ब्रह्मणः अपि सर्वव्यापकत्वं भवति ब्रह्मणः अक्षरमेव ब्रह्म शब्द एव ब्रह्म ब्रह्मणः यथा सर्वव्यापकत्वं तद्वत् अक्षरस्यापि शब्दस्यापि सर्वव्यापकत्वम् उक्तं भवति विवर्तते अर्थभावेन एष शब्दरूपं ब्रह्म एव अर्थरूपेण विवर्तते अर्थरूपेण विवर्तते अर्थः पदार्थः खडपदार्थः वृक्षपदार्थः गोरूपः पदार्थः एतादृश पदार्थरूपेण विवर्तते पदार्थाः सर्वेपि कस्य विवर्तः शब्दब्रह्मणः विवर्तः वेदान्तिमते पदार्थाः सर्वेपि ब्रह्मणः विवर्ताः अस्माभिरुच्यते ब्रह्म शब्द एव स्फोट एव अतः पदार्थाः सर्वेपि शब्दब्रह्मणः विवर्तः इति विवर्तो नाम कः इति चेत् विवर्तः पूर्वस्थितिं प्रापयितुं यद् शक्यं भवति तदेव किमुच्यते विवर्तः इत्युच्यते अत्र पूर्वस्थितिः अत्र अस्माभिरुच्यते रज्जुसर्पबुद्धिः तत्र रज्जुं दृष्ट्वा सर्पबुद्धिः जायते परन्तु अज्ञानस्य यदा निवृत्तिः भवति तदानीम् अयं रज्जुरेव इति बोधः जायते अयं न सर्पः अयं रज्जुरेव तद्वत् ब्रह्मणः विवर्तं भवति पदार्थः ज्ञाने जाते तु ब्रह्मज्ञाने जाते तु ब्रह्म एव न किञ्चित् अन्यम् अस्ति इति बोधः जायते एवञ्च जीवस्यापि किं सम्पद्यते ब्रह्मत्वमेव सम्पद्यते ब्रह्मज्ञानी ब्रह्म एव भवति ब्रह्मवेत् ब्रह्म एव भवति इत्युच्यते एवं तथा च किमर्थमिदमुच्यते इति चेत् विवर्तस्य परिणामस्य च भेदः अस्ति इति बोधनाय परिणामः पूर्वावस्थां प्रापयितुं न शक्यते दुग्धः दधि भवति दधि किं न भवति पश्चात् दुग्धो न भवति तत्र परिणामस्य पूर्वावस्थां प्रापयितुं शक्तिः नास्ति अतः तद्व्यत्यासबोधनाय विवर्तः किम् इत्युक्तम् तत्र तथा च
विवर्तते अर्थभावेन इदं शब्दब्रह्मेव अर्थभावेन विवर्तते जगतः प्रक्रिया यतः भवति जगतः प्रक्रिया जगतः व्यवहारः शब्दादेव भवति यदि शब्दः नास्ति तर्हि कोऽपि व्यवहारः न स्यात् अतः शब्दस्यैव ब्रह्मत्वेन अत्र अत्र उक्तिः क्रियते शब्दः नास्ति तर्हि कस्यापि पदार्थस्य व्यवहारः कर्तुं न शक्यते इदम् अन्धं तमकृष्णं जायेत भुवनत्रयं यदि शब्दाह्वयं ज्योतिः आसंसारं न यदि शब्दाह्वयं ज्योतिः आसंसारं न दीप्यते इति इदम् अन्धं तमकृष्णं जायेत भुवनत्रयं भुवनत्रयम् अन्धं तमः जायेत कुतः वृक्षः तत्र अस्ति वा न वा परन्तु वृक्षं प्रतिपादयितुं किं नास्ति शब्दः नास्ति शब्दाभावे कथं प्रतिपादयितुं शक्यते पुस्तकमस्ति प्रतिपादयितुं शब्दः नास्ति एवं शब्दाभावे कस्यापि पदार्थस्य व्यवहारः न भवति इति शब्दब्रह्मणः एव वैयाकरणैः प्राधान्यम् उक्तम् अतः यथा जगत् ब्रह्मणः विवर्तं भवति वेदान्तिमते तद्वत् शब्दब्रह्मणः विवर्तं भवति जगत् इति वैयाकरणमते इत्युक्तं भवति अनादिनिधनं ब्रह्म इत्यादि कारिकया इदानीं शब्दः अत्र किम् उक्तं स्फोटः मध्यमा वाक् तेन तत्र वायुना अभिव्यक्तः वाक् स्फोट इत्युच्यते सः स्फोटः एकः नित्यः च इत्युक्तम् अतः वैयाकरणैः शब्दस्य नित्यत्वम् उच्यते इति तत्र न केवलं नित्यत्वम् अखण्डत्वं च उच्यते अखण्डाद् वाक्यादेव अर्थबोधः इत्यतः शब्दस्य अखण्डत्वम् उच्यते तत्र स च यद्यप्येको अखण्डश्च तथापि इत्यनन्तरं तस्य कस्यापि पदस्य अभावः वर्तते स च यद्यप्येको अखण्डश्च तथापि बहुधा व्यवहारः क्रियते इति यद्यपि अखण्डः एकश्च तथापि जपाकुसुमादि लौहित्य पीतत्वादि व्यञ्जकोपरागवशात् लोहितः पीतः स्फटिकः इति भानवत् वर्णादि व्यङ्ग्यः वर्णरूपः पदरूपो वाक्यरूपश्च यथा च मुखे मणिकृपाणदर्पणव्यञ्जक उपाधिवशात् दैर्घ्यवर्तुलत्वादिभानं तद्वत् तदुक्तं तद्वत् किं भवति अनेकत्वं भवति अथवा भेदो भवति इति तादृशं पदं तत्र न विद्यते यद्यपि स्फोटः कीदृशं भवति एको अखण्डश्च भवति तथापि तत्र भेदः भवति कीदृशः भेदः वर्णस्फोटः इदं किमर्थम् उच्यते इति चेत् ग्रन्थ आरम्भे एव किमुक्तं स्फोटानां भेदः उक्तः वर्णस्फोटः पदस्फोटः वाक्यस्फोटः इति 8 स्फोटाः इति ग्रन्थ आरम्भे एव उक्तम् इदानीं तु उच्यते स्फोटः अखण्डः एकः नित्यः इति तत्र अतः तत्र विरोधः स्यात् अतः उच्यते तादृशविरोधपरिहाराय उच्यते यद्यपि एकः अखण्डश्च भवति स्फोटः तथापि तत्र भेदो वर्तते तत्र भेदाः वर्तन्ते कीदृशभेदाः वर्णस्फोटः पदस्फोटः वाक्यस्फोटः इति भेदाः तत्र वर्तन्ते इति कथं जायते भेदः जपाकुसुमादि लौहित्व पीतत्वादि व्यञ्जक उपरागवशात् अत्र स्फटिकः अत्र वर्तते स्फटिकस्य
प्रत्येकं वर्णः नास्ति। रक्तं जपाकुसुमं तत्र वर्तते। स्फटिकस्य समीपं रक्तं जपाकुसुमं वर्तते। तदानीं स्फटिकस्य रक्तवर्णत्वं स्यात्। तथा च उपरागवशात् जपाकुसुमस्य वर्णोपरागवशात् स्फटिकस्यापि रक्तवर्णत्वं स्यात्। तद्वत् पीतवर्णोपरागात् स्फटिकस्य पीतत्वं, नीलवर्णोपरागात् स्फटिकस्य नीलत्वम् इत्यादिकं तत्र सम्भवति। तथा च एक एव स्फटिकः तत्र वर्तते, तस्य वर्णः कोऽपि नास्ति। तथापि रक्तवर्णोपरागात् रक्तवर्णत्वं जायते, रक्तस्फटिकः इति व्यवहारः जायते। नीलवर्णोपरागात् नीलस्फटिकः इति व्यवहारः जायते, पीतस्फटिकः इति व्यवहारः जायते। तद्वत् तदत्र प्रथममुक्तं जपाकुसुमादिलौहित्यपीतत्वादि व्यञ्जक उपरागवशात् लोहितः पीतः स्फटिकः इति व्यवहारः। तद्वत् मणिकृपाणदर्पण व्यञ्जकोपरागवशात् मुखस्य अनेक आकृतिः, मुखस्य स्वतः काचिदाकृतिः वर्तते, तत्र भेदः नास्ति, एका एव तत्र आकृतिः। परन्तु मणिः रत्ने मुखं पश्यति, तदानीं मुखस्य वर्तुलाकृतिः स्यात्। कृपाणः असिः दीर्घाकृतिः, तस्मिन् मुखदर्शने तु मुखस्यापि दीर्घाकृतिः स्यात्। तथा च मुखस्य काचिदाकृतिः वर्तते, तत्र भेदः नास्ति। स्फोटस्य यदा भेदः नास्ति तद्वत् मुखस्य भेदः नास्ति, स्फटिकस्य भेदः नास्ति। यद्यपि मुखस्य भेदः नास्ति तथापि मणौ रत्ने मुखं पश्यति तर्हि वर्तुलाकृतिः स्यात्। कृपाणे मुखदर्शने तु दीर्घाकृतिः स्यात्। साधारणदर्पणे मुखदर्शने सति भेदः नास्ति, अस्माकं मुखं तथैव पश्यामः। कदाचित् दर्पणानामपि भेदः अस्ति तर्हि दर्पणानामपि आकृतिभेदः स्यात्। तादृश आकृतिभेदः अस्ति तर्हि तत्रापि मुखस्य भेदः स्यात्। एवं च इदानीं किम् उक्तं भवति, तत्र स्फोटस्य भेद अभावेपि उपरागपदार्थवशात् रक्तस्फटिकः नीलस्फटिकः इत्यादि व्यवहारः दृश्यते। मुखस्य आकृतिविशेष अभावेपि वर्तुलं मुखं दीर्घं मुखम् इत्यादि व्यवहारः भवति। कुतः? दर्पणादीनाम् उपरागवशात्, वज्र असि इत्यादीनाम् उपरागवशात्। तद्वत् एकोऽपि अखण्डोऽपि स्फोटः वर्णेन व्यज्यते, तत्र वर्णस्फोटः। पदैः व्यज्यते उपरागः, अतः पदस्फोटः। वाक्येन व्यज्यते तर्हि वाक्यस्फोटः इति। एकस्यैव अखण्डस्य स्फोटस्य वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः इति विभागः उपपद्यते एव इति। उपपद्यते एव। तदुक्तं पदेन वर्णा विद्यन्ते, वाक्येषु अवयवा न च वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन इति। तत्र वाक्येषु अवयवा वर्णेषु अवयवा इत्यपि पाठः वर्तते। पदेन वर्णा विद्यन्ते, पदं तादृशम् अर्थं बोधयति। तत्र वर्णाः न विद्यन्ते, पदम् एकं भवति। अतएव एक इन्द्रशब्दः इत्यादि उक्तं, पदम् एकं भवति। तत्र किं नास्ति, वर्णाः
न सन्ति इति वक्तुं शक्यते। प्रकृतिप्रत्ययविभागः नास्ति इत्यपि वक्तुं शक्यते। पदेन वर्णाः विद्यन्ते। वाक्येषु अवयव पदानि, वाक्येषु पदानि अवयवानि न विद्यन्ते। तदत्र अनेनैव सिद्धं। वाक्यात् पदानाम् अत्यन्तम् इत्यनेनैव सिद्धम्। अतः वर्णेषु अवयवा न च इति गृह्यते। वर्णेषु अवयवा न च। कीदृशः वर्णः? ऐकारः श्रूयते। ऐकारः आकार एकारयोः स्थाने जातः, अथवा आकार ऐकारयोः स्थाने जातः। कृष्ण एकत्वं, कृष्णैकत्वं, कृष्ण ऐक्यम् इत्यादिरीत्या जायते। एवञ्च तत्र वर्णद्वयं वर्तते। ऐकारे अकारः एकारश्च वर्तते, औकारे अकारः ओकारश्च वर्तते। परन्तु तादृशं नास्ति। ऐकारे एक एव, औकारः एक एव। तत्र किं नास्ति? भेदः नास्ति, अवयवाः नास्ति। वाक्याद् पदानाम् अत्यन्तं प्रविवेकः नास्ति, भेदः नास्ति। वाक्याद् पदानां प्रविवेकः नास्ति, भेदः नास्ति इत्युच्यते वाक्यप्रत्ययकारेण। तेन च वाक्यस्य स्फोटस्य अखण्डत्वं वर्तते। केवलम् उपरागवशात् स्फटिकस्य यथा भेदः, मुखस्य यथा भेदः, तद्वदेव वर्णस्फोटः इत्यादिकम् उच्यते इति सिद्धान्तितं भवति।